अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः। अभूमिर्भूमिर्यो नदजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थ वेदान्तार्थः प्रकाश्यते। अथ वेदान्तदीपे प्रथमाध्याये तृतीये पादे द्वितीयम् अधिकरणं भूमाधिकरणम्। भूमा सम्प्रसादादध्युपदेशात् धर्मोपपत्तेश्च इति सूत्रद्वयात्मकम् इदमधिकरणम्। अधिकरणस्यास्य पारायणं छान्दोग्ये यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यद्विजानाति स भूमा इत्यत्र भूमशब्दनिर्दिष्टः निरतिशयवैपुल्यविशिष्टसुखस्वरूपः किं प्रत्यगात्मा उत परमात्मा इति संशयः। प्रत्यगात्मेति पूर्वः पक्षः तरतिशोकमात्मविद् इति प्रक्रम्य नामादिपरम्परया उत्तरोत्तरभूयस्त्वेन प्रश्नप्रतिवचनाभ्यां प्रवृत्तस्यात्मोपदेशस्य प्राणशब्दनिर्दिष्टे प्रत्यगात्मनि समाप्तिदर्शनात् प्रत्यगात्मन एव भूमसंशब्दनम् इति निश्चीयते। राद्धान्तस्तु यद्यपि प्रश्नप्रतिवचनाभ्याम् उत्तरोत्तरभूयस्तवचनं प्राणे पर्यवसितं तथापि प्राणवेदिनोऽतिवादित्वमुक्त्वा एष तु वा अतिवदति यः सत्येनातिवदतीति तु शब्देन उपासकभेदं प्रतिपाद्य तस्य सत्योपासकस्य पूर्वस्मादाधिक्योपदेशात् सत्यशब्दाभिधेयं परं ब्रह्मैव भूमविशिष्टम् इति। सूत्रार्थस्तु भूमगुणविशिष्टं परं ब्रह्मैव सम्प्रसादात् अध्युपदेशात्। सम्प्रसादः प्रत्यगात्मा एष सम्प्रसादोऽस्माच्छरीरात् समुत्थाय परञ्ज्योतिरुपसम्पद्य स्वेन रूपेणाभिनिष्पद्यते इत्याद्युपनिषत्प्रसिद्धेः। एष तु वातिवदतीति प्रत्यगात्मनो अधिकतयोपदेशात् अतिवादित्वं हि स्वोपास्याधिक्यवादित्वं। धर्मोपपत्तेश्च स्वाभाविकामृतत्व स्वमहिमप्रतिष्ठितत्व सर्वात्मत्व सर्वोत्पत्तिहेतुत्वादीनां भूम्निश्रूयमाणानां धर्माणां परस्मिन्नेव ब्रह्मण्युपपत्तेश्च भूमा परं ब्रह्मैव इति भूमाधिकरणम्। छान्दोग्योपनिषदि यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यद्विजानाति स भूमा इत्यादिना भूमशब्देन उपपादनं परमपुरुषस्य करोति। तत्र भूमशब्दस्य अर्थः अधिकः इत्यर्थः। भूमा यद् अधिकः अधिकादधिकः। भूम्नि भूमत्वम् अस्ति, अतः पृथिव्याः कृते अपि भूमिः इति नाम। यत्र भूमः वर्तते सः स भूमिः नाम आधिक्यम् इत्यर्थः। समस्त ऐश्वर्यस्य शेवधिस्थानं निधिस्थानं पृथिवी इति कृत्वा
तादृश आधिक्यस्य ऐश्वर्य आधिक्यस्य भूम्नि एव भूमावेव विद्यमानत्वात् भूमविशिष्टत्वात् भूमिः इति पृथिव्याः नामान्तरम्। अत्र तु स्पष्टरूपेण उपपादयति यत्र नान्यत् पश्यति नान्यद् विजानाति तं विना अन्यं कमपि न पश्यति अन्यद् न विजानात्यपि तत्तादृशं वस्तु भूमशब्दनिर्दिष्टम्। सामान्यरूपेण लोकेपि एवमेव वर्तते। ये परम् ऐश्वर्यं पश्यन्ति तेषां कृते तद्विना अन्यत् किमपि दृष्टिगोचरमेव न भवति। ते चिन्तयन्त्यपि ऐश्वर्येणैव अहं सर्वं साधयामि इत्येवमपि। अतः येषां केचन ज्ञाननिधयः ज्ञानिनः पूर्णरूपेण पाण्डित्यं भवति, ते चिन्तयन्ति मदीयपाण्डित्यस्य पुरस्तात् अन्यत् किमपि नास्त्येव, अहमेव लोके अधिकः इत्येवं रूपेण चिन्तयन्ति। राजानः अधिकारपदे विद्यमानाः अधिकारमेव अधिकादधिकम् इत्येवं रूपेण चिन्तयन्तः तस्मिन्नेव आधिक्यं ते पश्यन्ति। भवन्तः सर्वेपि किमपि वा कुर्वन्तु, अस्माकं सविधे तु अधिकारोऽस्ति, अतः वयं किमपि साधयितुं शक्नुमः इत्येवं रूपेण अधिकारिपदे विद्यमानाः अधिकारमेव ऐश्वर्यम् इति मन्वानाः चिन्तयन्ति। लोकेपि एवमस्ति इति चेत् परमपुरुषः परमात्मा परं ब्रह्म वैकुण्ठे अक्षरे धाम्नि विराजते, त्रिपाद्विभूतौ वर्तते। एकपाद्विभूतौ एकं कोणं मदीयं राज्यं मदीयं चक्राधिपत्यम् इति चिन्तयन् राजा एव अहमेव अधिकः इति चिन्तयति चेत् सः परमपुरुषः परमात्मा त्रिपाद्विभूतेः अधिपतिः, सः तु एतेषां सर्वेषामपेक्षया तु भूमा एव अधिकः एव। अतः सद्विद्योपासकाः ब्रह्मज्ञानिनः परमपुरुषं साक्षात्कुर्वन्ति, परमात्मानमेव सर्वत्रापि पश्यन्ति। अतः तं विना अन्यत् किमपि न पश्यन्ति, ते एव अधिकादधिकाः। यतोहि सः अधिकः, कः? परमपुरुषः। अतः परमपुरुषः एव भूमा। यत्र नान्यत् पश्यति नान्यद् विजानाति स भूमा इत्येवं रूपेण वाक्यम्। यत्र नान्यत् पश्यति इति सर्वनामशब्दस्यैव विद्यमानत्वात् साक्षात् परमात्मवाचकस्यापि शब्दस्य तत्र अविद्यमानत्वात् सन्देहः उद्भवति। किञ्च तत्र प्रकरणे एकस्मादेकम् अधिकम् एकस्मादेकम् अधिकम् इत्येवं रूपेण नामाधिकम् उच्यते। नाम अधिकम्, अधिकारः अधिकः, ऐश्वर्यम् अधिकम्, एवम् अन्यत् प्राणः अधिकः, इन्द्रियाणि अधिकानि, मनः अधिकम्, एवं रूपेण एकैकमपि अधिकादधिकम् इत्येवं रूपेण उच्यमानमायाति। अन्ततो गत्वा निरतिशयवैपुल्यं, भूमा चेत् अधिकं विपुलं, तदपि कीदृशं विपुलं चेत् निरतिशयविपुलम्। एतस्मात् समानं वैपुल्यम् अन्यत्र कुत्रापि न भवति। तादृशं वैपुल्यं तत्र विद्यमानं वर्तते। तादृशवैपुल्यविशिष्टम् इति चेत् तत् परं ब्रह्म। तत्र विपुलं किं वर्तते? तत्र अधिकम् इति चेत् अधिकं सुखम् इत्यर्थः। कुत्र? परमपुरुषस्य सन्निधौ। अत्र सर्वत्रापि ऐश्वर्याधारितं सुखम्, अधिकाराधारितं सुखम्, इन्द्रियादिपाटव आधारितं सुखं, मनोरूप अन्तरिन्द्रियस्य सञ्चरणादिना आगच्छति तत्तादृशं सुखम्। एतत् सर्वं सुखमपि सीमितं भवति, नाम परिमितं भवति। परमपुरुषस्य लोके प्राप्यमानं यत् सुखं वर्तते तत् सुखं निरतिशयं सुखम्। अतः तद्भूमा नाम निरतिशयसुखविशिष्टम् इत्यर्थः। अत्यधिक
परमातिशय सुखविशिष्टमिति चेत् परं ब्रह्मैव परमात्मैव परमपुरुषः एव। अतः तदाधारेण तत्र आयाति। इदानीम् अत्र प्रकरणे निरतिशयसुखविशिष्टं विशिष्टस्वरूपं किं प्रत्यगात्मा उत परमात्मा इति संशयः। यत्र तु नान्यत् पश्यति इति वाक्यं तत् आत्मसन्तोषे अपि भवति, आत्मनि एव सर्वं पश्यति, तदानीम् आत्मनि एव विद्यमानः सः स्वयं स्वस्मिन्नेव सुखम् अनुभवन् स्वात्मनि विद्यमानत्वमेव निरतिशयसुखम् इत्येवं रूपेण मनुते। संकुचितस्वभावाः केचन स्वस्मिन्नेव विद्यमानाः अन्तः सुखम् अनुभवन्तः भवन्ति। विपुलस्वभावाः असंकुचितस्वभावाः नाम पूर्णरूपेण दृष्टिः येषां विस्तृतं तत्तादृशाः कूडिरुंदु कुळिरुंदु इत्याद्युक्तरीत्या सर्वैः सहैव सगोष्ठ्यां विद्यमानाः एव तमेव सुखम् इत्येवं रूपेण भावयन्ति। नाम सर्वैः सह मिलित्वा सुखम् अनुभवन्ति। एतत् सर्वापेक्षयापि सुखमिति चेत् परमपुरुषलोके प्राप्यमानं सुखम्, परमपुरुषस्य अनुभवे न प्राप्यमानं सुखम्। अतः निरतिशयसुखविशिष्टं किं वैपुल्यसुखस्वरूपं किं तत् किं प्रत्यगात्मस्वरूपम् उत परमात्मस्वरूपम् इति संशयः। परं प्रत्यगात्मा इति पूर्वः पक्षः। पूर्वपक्षस्य कृते किं बीजं तत्र इति चेत् तत्र तरति शोकम् आत्मविति इत्याकारकं वाक्यम् आयाति तस्मिन्नेव प्रकरणे 7मे अध्याये एव। यः आत्मानम् आत्मवित् सः शोकं तरति। नाम आत्मानं जानाति सः शोकात् उद्धृतो भवति। यावत्पर्यन्तम् आत्मज्ञानं न भवति तावत्पर्यन्तं शरीरे एव वर्तते, अतः शोकः, प्रपञ्चे एव भवति, अतः शोकः। यदा च आत्मानं जानाति अनन्तरं शोको नास्ति। एतत् शोकं सर्वमपि शोकादिकं निखिलमपि शरीरसम्बन्धात् बन्धुमित्रादिसम्बन्धात् आगतं। शरीरम् इत्याकारकं यद्वर्तते तत् आत्मापेक्षया सर्वथा भिन्नम्। आत्मा अन्यः। एतत् शरीरसम्बन्धी सुखादिकं दुःखादिकं वेदनादिकं यद्वर्तते तत् आत्मनि न भवति इत्येवं रूपेण यदा जानाति, आत्मतत्त्वं जानाति, तदनन्तरं तु शोको नास्ति। तत्र वाक्यं वर्तते तरति शोकमात्मवित् इति। तत्र आरभ्य नामादिपरम्परया प्रथमं नाम्नि बुद्धिः वैपुल्यबुद्धिः, अनन्तरं मन्दं मन्दम् इन्द्रियादिषु प्राणेषु मनसि बुद्धौ ऐश्वर्ये सर्वत्रापि आयाति मन्दं मन्दं। तत्र सर्वत्रापि संसारे अपि वैपुल्यबुद्धिः आयाति, भूमत्वबुद्धिः, स्वक्षेत्रे भूमत्वबुद्धिः, स्वगृहे भूमत्वबुद्धिः, स्वीयेन सम्पादिते ऐश्वर्ये भूमत्वबुद्धिः, भूमसुखविशिष्टम् अधिकादधिकसुखम् अत्रैव इत्येवं रूपेण चिन्तयति। स्वकीये ज्ञाने वैपुल्यबुद्धिः भूमत्वबुद्धिः। एतत् नाम तत्र निरतिशयसुखविशिष्टबुद्धिः। एवं प्रक्रम्य क्रमेण उत्तरोत्तरभूयस्त्वेन प्रश्नप्रतिवचनापि इतोपि भूयः किम् इतोपि भूयः किम् इति पृच्छति। तदनुगुणत्वेन रूपेण अग्रे अग्रे भूमविशिष्टं यद्वर्तते तत् उपदिशति। तत्कृते आत्मोपदेशः क्रियते। आत्मोपदेशः अपि प्राणशब्देन करोति। प्राणशब्दः इन्द्रियवाची अपि भवति, मुख्यप्राणवाची अपि भवति, आत्मवाची अपि भवति। अत्र प्राणशब्दनिर्दिष्टे प्रत्यगात्मनि तत्र समाप्तिः दृश्यते। उत्तरोत्तरं भूयस्त्वम् उक्त्वा अन्ततो गत्वा प्राणशब्दनिर्दिष्टे आत्मनि समाप्तिः भवति। प्राणशब्दविशिष्टे आत्मनि समाप्तिर्भवति चेत् आत्मा तु प्रत्यगात्मा एव प्राणशब्दनिर्दिष्टः आत्मा इति चेत्, परमात्मा तु प्राणशब्दनिर्दिष्टः आत्मा न भवति। यतोहि एषः आत्मा एतादृशः प्राणाधीनः।
अतः प्रत्यगात्मनः एव भूमसंशब्दनम् इति निश्चीयते। अतः अत्र भूमा इत्यनेन कस्य उपपादनं चेत् प्रत्यगात्मनः एव इति पूर्वपक्षिणाम् आशयः। एवञ्चेत् राद्धान्तस्तु सत्यं प्रश्नप्रतिवचनं वर्तते। क्रमेण उत्तरोत्तरं ततीयं भूमस्त्वम् उपपादयति। यदि उत्तरोत्तरभूयस्त्ववचनमपि वर्तते, उत्तरोत्तरभूयस्त्ववचनं प्राणे पर्यवसितमपि भवति, नाम प्राणशब्दनिर्दिष्टे आत्मनि इत्येवं रूपेण। तथापि प्राणवादिनः अपेक्षया अपि अतिवादित्वं, तदपेक्षयापि अतिवदति, नाम ततोप्यतिशयेन विद्यमानं किमपि अस्ति वा इत्येवं रूपेण प्रश्नं कृत्वा तत्र येष तु वा अधिवदति यः सत्येनातिवदति इत्येवं रूपेण उपपादिति। पूर्वं येष तु वा अधिवदति यः प्राणेन अतिवदति इत्येतावत्पर्यन्तमासीत्, तेन पूर्णमभूत्। अनन्तरं पुनः प्रश्नं कृत्वा यः सत्येनातिवदति इत्येवं रूपेण अन्ते अस्ति। प्राणशब्देन तत्पर्यवसितं नास्ति। ततोप्यग्रे एकं वाक्यं वर्तते, येष तु वा अधिवदति यः सत्येनातिवदति इति। एते सर्वेपि प्राणपर्यन्तं विद्यमानाः सर्वेपि अधिकादधिकाः उत्तरोत्तरम्। एतत् सर्वम् एकत्र तद्विना यः सत्यं विज्ञाय, सत्यस्वरूपं परमपुरुषं विज्ञाय अहं सर्वं जानामि अतिवदाति, सः अहं सर्वं ज्ञातवान् इत्येवं रूपेण भावयति, सः अतिवदति, नाम सः निरतिशय ज्ञानवान् भवति। अतिवादी चेत् अधिकज्ञानं प्राप्य व्याख्यानं कर्तुं योग्यः। अतिवदति, अतिशयेन वदति, अधिकादधिकरूपेण वदति। कं वदति? परमपुरुषं वदति। अतः यः सत्येन अतिवदति, परमपुरुषेण अतिवदति, सः अतिवदति इत्येवं रूपेण कथनवेलायां येष तु वा इत्यनेन पूर्वं यावत् एतावत्पर्यन्तं प्राणशब्दनिर्देशपर्यन्तं यदुक्तं तत्सर्वं विहाय एतेभ्यः सर्वेभ्यः अपि अतिशायितरूपेण सत्यशब्दनिर्दिष्टस्य उपपादनं कृतम्। अतः अत्र सत्यशब्देन तु अपि उपपादनं न जीवस्य, जीवापेक्षया प्राणशब्दनिर्दिष्टापेक्षया भिन्नस्य परमपुरुषस्यैव। अतः सत्यशब्दनिर्दिष्टः यः परमात्मा सः अत्र भूमशब्देन उक्तः। एतत् तदेव वदति, पश्यन्तु। येष तु वा अधिवदति यः सत्येनाधिवदति इति तुशब्देन उपासकभेदं प्रतिपाद्य प्राणशब्दनिर्दिष्टस्य परमपुरुषस्य उपासकः तेभ्यः सर्वेभ्यः अपेक्षया येषः सत्यशब्दनिर्दिष्टस्य परमपुरुषस्य उपासकः भिन्नः, अधिकः, एतेभ्यः भिन्नः इति भेदम् उपासकभेदं प्रतिपाद्य तस्य सत्योपासकस्य पूर्वस्मात् आधिक्योपदेशात् प्राणशब्दनिर्दिष्टपर्यन्तं उक्त उपासकाः ये वर्तन्ते तेषां सर्वेषाम् उपासकानाम् अपेक्षया सत्यशब्दनिर्दिष्टपरमपुरुष उपासकः अधिकः इत्येवं रूपेण उपदेशात् सत्यशब्दाभिधेयं परं ब्रह्मैव भूमविशिष्टम् अधिकसुखविशिष्टम् अधिकम् इत्यर्थः। तदेव अत्र सूत्रेपि भूमा कः परमात्मा कुतः सम्प्रसादादध्युपदेशात्। सम्प्रसादः नाम प्रत्यगात्मा जीवः, जीवात् आधिक्येन उपदेशात्। जीवः कः? प्राणशब्देन निर्दिष्टः, तस्मात् आधिक्येन सत्यशब्दनिर्दिष्टः उपदिष्टः। अतः स एव भूमा, न तु प्राणशब्दनिर्दिष्टः जीवः भूमा। भूमा भूमगुणविशिष्टं परं ब्रह्मैव कुतः सम्प्रसादादध्युपदेशात्। सम्प्रसादः प्रत्यगात्मा, तस्मात् अधिकोपदेशात्, तस्मात् आधिक्येन उपदेशात्। कुत्र? यत् येष तु वा अतिवदति यः सत्येनाधिवदति इत्यनेन।
सम्प्रसादशब्दः कथं जीववाचकः इड्जट् तत्कृते एकं प्रमाणं दर्शयति एष सम्प्रसादोऽस्माच्छरीरात् समुत्थाय एषः पाञ्चभौतिकः देहः एतस्मात् देहात् समुत्थाय परञ्ज्योतिरुपसम्पद्य कः सम्प्रसादः प्रत्यगात्मा परञ्ज्योतिरूपेण विद्यमानं परमपुरुषम् उपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते स्वस्वरूपेण अभिनिष्पद्यते स्वस्वरूपं तत्कृते आविष्कृतं भवति तदुक्तं खलु गुणाष्टकविशिष्टं भवति इत्यादि उपनिषत् प्रसिद्धेः कुत्र सम्प्रसादशब्देन जीवस्य उपनिषदि अपि प्रसिद्धेः विद्यमानत्वात् एष तु वा अतिवदति इति प्रत्यगात्मनोऽधिकतया उपदेशात् एष तु वा अतिवदति यः सत्येनादिवदति इति सम्प्रसादात् आधिक्येन उपदेशः कृतः कस्य सत्यशब्दनिर्दिष्टस्य परमपुरुषस्य परं ब्रह्मतत्त्वस्य अतः स एव भूमा नाम तदेव भूमगुणविशिष्टं तदेव निरतिशयसुखविशिष्टम् इत्यर्थः अतिवादित्वं हि सोपास्याधिक्यवादित्वम् अतिवादित्वम् इत्युक्तं खलु किं नाम अतिवादित्वं स्वयं यद् उपासते तदपेक्षया इदम् अधिकम् इत्यर्थः उपासनं पूर्वं प्राणशब्दनिर्दिष्टस्य प्रत्यगात्मनः आसीत् तस्मात् अधिकम् इति चेत् अतिवादित्वं सत्यशब्दनिर्दिष्टे अस्ति नाम परब्रह्मणि अस्ति इत्यर्थः अतः तदेव अधिकम् इत्यर्थः तमेव भूमा इत्येवं रूपेण उपपादयति इत्यर्थः अत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति सा भूमा इति उक्तं भूमा इति चेत् परमात्मवाचकशब्दः न परमात्मवाचकशब्दः नास्ति भूमा इति चेत् अधिकसुखविशिष्टम् इत्यर्थः अधिकसुखविशिष्टम् इत्यनेन कस्य निर्देशः किं सत्यशब्दनिर्दिष्टस्य परमपुरुषस्य अथवा प्राणशब्दनिर्दिष्टस्य जीवस्य इति संशयः प्राणशब्दनिर्दिष्टे एव पूर्णं भवति इति पूर्वः पक्षः न तस्मादधिकरूपेण सत्यशब्दनिर्दिष्टः उक्तः एष तु वा अतिवदति इत्यनेन तत्र तुशब्देन पूर्वं यत् उपासनं प्राणशब्दनिर्दिष्टस्य जीवस्य आसीत् तदपेक्षया इदं भिन्नम् अधिकम् इत्युक्तं तदेव अतिवादित्वं तस्मिन् प्रोक्तम् अतिवादित्वम् इति चेत् कोऽर्थः स्वोपास्यात् आधिक्यम् इत्यर्थः स्वोपास्यं पूर्वं प्रत्यगात्मा आसीत् तस्मात् आधिक्यं सत्यशब्दनिर्दिष्टे परे ब्रह्मणि इत्यर्थः अत्र नान्यत् पश्यति नान्यत् शृणोति इति उपासकानां कृते वा उपासकः अन्यत् किमपि न पश्यति अन्यत् किमपि न विजानाति तदेकमेव पश्यति तदेकस्मिन्नेव भवति तदेव भूमा इति अत एव अहम् उक्तवान् केचन धनोपासकाः भवन्ति केचन अधिकारोपासकाः भवन्ति तेषां कृते तदेव अधिकं भाति तस्मात् अन्यदधिकमेव न भाति कामुकानां कृते तदेव अधिकं भवति व्यसनिनां कृते व्यसनविषयः अधिकः भवति एवं परमपुरुषव्यसनिनां कृते परमपुरुषस्य अनुसन्धानमेव अधिकं भवति तस्मिन्नेव लीनाः भवन्ति एवं रूपेण अन्यद्विजानाति अन्यन्न शृणोति अन्यन्न पश्यति तत्रैव भवति इत्यर्थः केचन मन्दिरात् बहिरेव नागच्छन्ति तत्रैव भवन्ति तत्रैव आनन्दम् अनुभवन्ति तत्तादृशाः अपि एवं पूर्वं वयं सर्वेपि कृष्णवाद्यासदृशानां कृते वारं वारं उपपादनं कुर्वन्तः आस्म तद्विना अन्यत् किमपि नास्ति गृहमपि न गच्छन्ति ते अधिकं समयं तत्रैव यापयन्ति अर्चावतारे एव एतादृश आनन्दानुभूतिः एवञ्च पूर्णरूपेण तस्मिन्नेव परमपुरुषे एव लीनाः भवन्ति इत्यर्थः तदनुभवे एव अतः सः प्रत्यगात्मनः अपेक्षयापि अधिकः सत्यशब्दनिर्दिष्टे परमपुरुषे लीनः एवञ्च धर्मोपपत्तेश्च तत्र ये धर्माः प्रोक्ताः ते धर्माः अस्मिन्नेव उपपद्यन्ते के अमृतत्वं स्वमहिमप्रतिष्ठितत्वं सर्वात्मत्वं सर्वोत्पत्तिहेतुत्वं नाम सर्वकारणत्वम् इत्यर्थः सर्वोत्पत्तिहेतुत्वं समस्त
ಚಿದಚಿದಾತ್ಮಕ ಪ್ರಪಂಚ ಉತ್ಪತ್ತಿ ಕಾರಣತ್ವಂ ಸರ್ವಸ್ಮಿನ್ನಪಿ ವ್ಯಾಪ್ಯ ವೃತ್ತಿತ್ವಂ ಸರ್ವಾತ್ಮತ್ವಂ ಏವಂ ಸ್ವಮಹಿಮ ಪ್ರತಿಷ್ಠಿತತ್ವಂ ಪರಮಪುರುಷಃ ಸ್ವಮಹಿಮ್ನಿ एव प्रतिष्ठितो भवति वयं तु अन्यमहिम्नि प्रतिष्ठिताः भवामः नाम स्वाधारेण स्थिताः न भवामः परमपुरुषस्य महिमया वयं प्रतिष्ठिताः भवामः चिन्तयामः खलु यदि भगवतः उपासनमेव नास्ति तर्हि अस्माकं प्रतिष्ठा एव न भवेत् वयं किञ्चिदिव परमपुरुष उपासने स्मः अतः लोके अस्माकं कृते किञ्चिदिव प्रतिष्ठा इव भाति महिमा इव भाति परमपुरुषस्तु अन्यस्य कस्यापि महिम्नि न प्रतिष्ठितः स्वमहिम्नि एव प्रतिष्ठितः तत्तादृशं स्वरूपं स्वाभाविक अमृतत्वं मृतिरहितत्वम् अस्माकमपि अमृतत्वं वर्तते परन्तु परमपुरुषाधीन अमृतत्वं जीवात्मनः मुक्तात्मनः नित्यात्मनः यत् परमपुरुषस्य तु स्वाभाविकम् अमृतत्वम् एतादृश अमृतत्व स्वमहिम्नि प्रतिष्ठितत्व सर्वात्मत्व सर्वोत्पत्तिहेतुत्वरूपाणां धर्माणां भूम्नि श्रूयमाणत्वात् एष तु वा यत्र नान्यत् पश्यति नान्यद् विजानाति नान्यत् शृणोति स भूमा इत्युक्त्वा तद्भूम्नि एव एते गुणाः उपपद्यन्ते श्रूयन्ते अतः श्रूयमाणानाम् एतेषां धर्माणां भूम्नि श्रूयमाणानाम् एतेषां धर्माणां परमात्मनि एव सम्भवात् प्रत्यगात्मनि सर्वथा असम्भवात् भूम्नि श्रूयमाणाः इमे धर्माः एव भूमशब्दनिर्दिष्टं परमात्मानं पूर्णरूपेण अस्मत्कृते समर्थयति इत्यर्थः परस्मिन्नेव ब्रह्मणि उपपत्तेः भूमा परं ब्रह्मैव न प्रत्यगात्मा इति भूमा सम्प्रसादादध्युपदेशात् धर्मोपपत्तेश्च इति सूत्रद्वयात्मकं भूमाधिकरणं श्रीमते रामानुजाय नमः। अग्रे अक्षराधिकरणं तदग्रिमे वर्गे आलोकयामः। पारायणं